श्री आञ्जनेय द्वादशनामस्तोत्रम्। हनुमानञ्जनासुनुः वायुपुत्रो महाबलः रामेष्टफल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। श्री शनैश्चर द्वादशनामस्तोत्रम्। शनैश्चर स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरी पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णों जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीरां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तरदशासु च। इति श्री शनैश्चर द्वादशनामस्तोत्रम्। श्रीराहु पञ्चविंशतिनामस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिः काचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुभीतिदः ग्रहराजसुधापायीराकातीत्यभिलाषकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तु दस्संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रीरक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवलम्। आरोग्यं पुत्रमतुलं श्रियं पशूंस्तथा ददाति राहुस्तस्मै तु यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेत्वर्षशतं नरः। इति श्रीस्कन्दपुराणे श्रीराहु पञ्चविंशतिनामस्तोत्रम्। श्रीकेतु पञ्चविंशतिनामस्तोत्रम्। केतुकालः कलयिता धूम्रकेतुर्विवर्णकः लोककेतुर्महाकेतुः सर्वकेतुर्भयप्रदः। रौद्रो रुद्रप्रियो रुद्रः क्रूरकर्मा सुगन्धधृक् पलाशधूमसङ्काशश्चित्रयत्योपवीतदृक्। तारागणविमर्दी च जैमिनेयो ग्रहाधिपः गणेशदेवो विघ्नेशो विशरोगार्तिनाशनः। प्रवृज्जादोद्यानदश्च तीर्थयात्रा प्रवर्तकः पञ्चविंशतिनामानि केतोर्यः सततं पठेत् तस्य नश्यति बाधा च सर्वा केतुप्रसादतः। धनधान्यपशूनां च भवेत् वृद्धिर्न संशयः। इति श्रीस्कन्दपुराणे श्रीकेतु पञ्चविंशतिनामस्तोत्रम्।